श्री शालिग्राम स्तोत्रम विनियोगः। ओम अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान ऋषिः नारायणो देवता अनुष्टुप छंदः। श्री शालिग्राम स्तोत्र मंत्र पाठे विनियोगः। युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम। श्री भगवान उवाच गंडक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजन विस्तीर्णा महाक्षेत्र वसुंधरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। शालिग्राम शिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्म कृत पापानां प्रायश्चित्तं य इक्षति शालिग्राम शिलावारि पापहारि नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शंखमध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्रांकितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः। योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। खंडिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं। नारायणो भवोद्देवश चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं संततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्मांगैरपि चिह्नितं। गोपदं यत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शंखचक्रगदाकूर्माः शंखो यत्र प्रदृश्यते। शंखवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्णद्वारेण संकीर्णा
पीतरेखा च दृश्यते, छत्राकारे भवेद्राज्यम्, वर्तुले च महाश्रियः, चिपिटे च महादुःखम्, शूलाग्रे तु रणं ध्रुवम्, ललाटे शेषभोगस्तु, शिरोपरि सुकाञ्चनम्, चक्रकाञ्चन वर्णानां, वामदेवस्य लक्षणम्, वामपार्श्वे च वैचक्रे, कृष्णवर्णस्तु पिंगलम्, लक्ष्मी नृसिंहदेवानां, पृथग्वर्णस्तु दृश्यते, लंबोष्ठे च दरिद्रं स्यात्, पिंगले हानिरेव च, लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवम्, पादोदकं च निर्माल्यं, मस्तके धारयेत् सदा, विष्णोर्दष्टं भक्षितव्यं, तुलसीदलमिश्रितं, कल्पकोटिसहस्राणि, वैकुण्ठे वसते सदा, शालिग्रामशिलाविन्दुर् हत्याकोटिविनाशनः, तस्मात् सम्पूजये ध्यात्वा, पूजितं चापि सर्वदा, शालिग्रामशिलास्तोत्रम्, यः पठेच्च द्विजोत्तमः, स गच्छेत् परमं स्थानम्, यत्र लोकेश्वरो हरिः, सर्वपापविनिर्मुक्तो, विष्णुलोकं स गच्छति, दशावतारो देवानां, पृथग्वर्णस्तु दृश्यते, ईप्सितं लभते राज्यं, विष्णुपूजामनुक्रमात्, कोट्यो हि ब्रह्महत्याना, मगम्यागम्यकोटयः, ताः सर्वानाशमायान्ति, विष्णुनैवेद्यभक्षणात्, विष्णोः पादोदकं पीत्वा, कोटिजन्माघनाशनम्, तस्मादष्टगुणं पापं, भूमौ बिन्दुनिपातनात्। युधिष्ठिर उवाच, श्रीदेवदेवदेवेश, देवतार्चनमुत्तमं, तत्सर्वं श्रोतुमिक्षामि, ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच, गण्डक्यां चोत्तरे तीरे, गिरिराजस्य दक्षिणे, दशयोजनविस्तीर्णा, महाक्षेत्रवसुन्धरा, शालिग्रामो भवेद्देवो, देवी द्वारावती भवेत्, उभयोः संगमो यत्र, मुक्तिस्तत्र न संशयः, शालिग्रामशिला यत्र, यत्र द्वारावती शिला, उभयोः संगमो यत्र, मुक्तिस्तत्र न संशयः, आजन्मकृतपापानां, प्रायश्चित्तं य इक्षति, शालिग्रामशिलावारि, पापहारि नमोस्तुते, अकालमृत्युहरणं, सर्वव्याधिविनाशनं, विष्णोः पादोदकं पीत्वा, शिरसाधारयाम्यहं, शङ्खमध्ये स्थितं तोयं, भ्रामितं केशवोपरि, अङ्गलग्नं मनुष्याणां, ब्रह्महत्यादिकं दहेत्, स्नानोदकं पिबेन्नित्यं, चक्राङ्कितशिलोद्भवं, प्रक्षाल्य शुद्धं तत्तोयं, ब्रह्महत्यां व्यपोहति, अग्निष्टोमसहस्राणि, वाजपेयशतानि च, सम्यक् फलमवाप्नोति, विष्णोर्नैवेद्यभक्षणात्, नैवेद्ययुक्तां तुलसीं च मिश्रितां, विशेषतः पादजलेन विष्णोः, योष्णाति नित्यं पुरतो मुरारेः, प्राप्नोति यज्ञायुतकोटिपुण्यं, खण्डिता स्फुटिता भिन्ना, वह्निदग्धास्तथैव च, शालिग्रामशिला यत्र, तत्र दोषो न विद्यते, न मन्त्रः पूजनं नैव, न तीर्थं न च भावना,
नस्तुतिरनोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं नारायणो भवो देवश चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं संततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्मांगैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शंखचक्रगदाकूर्माः शंखो यत्र प्रदृश्यते शंखवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रेतुरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिंगलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लंबोष्ठे च दरिद्रं स्यात् पिंगले हानिरेव च लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुंठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः ताः सर्वानाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो
देवी द्वारावती भवेत्। उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। शालिग्राम शिला यत्र यत्र द्वारावती शिला। उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्म कृत पापानां प्रायश्चित्तं य इक्षति। शालिग्राम शिलावारि पापहारि नमोस्तु ते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं। विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च। सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः। योष्णाति नित्यं पुरतो मुरारेः। प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च। शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना। न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय सम्भवम्। शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश् चक्रमध्ये च कर्मणा। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते। सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं। गोपदं यत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहम्। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्णद्वारेण सङ्कीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः। चिपिटे च महादुःखं शूलाग्रे तु रणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते। लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च। लग्नचक्रे भवेद्याधिर्विदारे मरणं ध्रुवं। पादोदकं च निर्माल्यं मस्तके धारयेत् सदा।
विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुंठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् संपूजयेध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः ताः सर्वानाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावतीशिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इक्षति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्कायसंभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणो भवो देवश् चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि
दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्मांगैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शंखचक्रगदाकूर्माः शंखो यत्र प्रदृश्यते। शंखवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः। चिपिटे च महादुःखं शूलाग्रेतुरणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिंगलं। लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते। लंबोष्ठे च दरिद्रं स्यात् पिंगले हानिरेव च। लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवं। पादोदकं च निर्माल्यं मस्तके धारयेत् सदा। विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा। शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः। तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा। शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथग्वर्णस्तु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः। ताः सर्वानाशमायान्ति विष्णुनैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम्। तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं। तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावतीशिला। उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इक्षति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं। विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं च
चक्रांकित शिलोद्भवम् प्रक्षाल्य शुद्धं तत्तोयम् ब्रह्महत्यां व्यपोहति अग्निष्टोम सहस्राणि वाजपेय शतानि च सम्यक् फलमवाप्नोति विष्णोर् नैवेद्य भक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम् खंडिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं नारायणो भवो देवश चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं संततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्मांगैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शंखचक्रगदाकूर्माः शंखो यत्र प्रदृश्यते शंखवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिंगलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लंबोष्ठे च दरिद्रं स्यात् पिंगले हानिरेव च लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुंठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रम् यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्याना
मगम्यागम्य कोटयः ताः सर्वानाशमायान्ति विष्णु नैवेद्य भक्षणात् विष्णोः पादोदकं पीत्वा कोटि जन्माघनाशनम् तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् युधिष्ठिर उवाच श्रीदेव देव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजन विस्तीर्णा महाक्षेत्र वसुंधरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इक्षति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणो भवो देवश चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते।
छत्राकारे भवेद्राज्यम् वर्तुले च महाश्रियः चिपिटे च महादुःखम् शूलाग्रे तु रणं ध्रुवम् ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनम् चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणम् वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिंगलम् लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिंगले हानिरेव च लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः ताः सर्वानाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम् तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावतीशिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इक्षति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च
शालिग्राम शिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्राम शिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं नारायणो भवो देवश चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं संततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्मांगैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शंखचक्रगदाकूर्माः शंखो यत्र प्रदृश्यते शंखवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रेतुरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिंगलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लंबोष्ठे च दरिद्रं स्यात् पिंगले हानिरेव च लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः ताः सर्वानाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्
उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इक्षति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं नारायणो भवो देवश चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं संततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रेतुरणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्याधिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दष्टं भक्षितव्यं
तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुंठे वसते सदा शालिग्रामशिलाविन्दुर् हत्याकोटिविनाशनः तस्मात् संपूजयेध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः ताः सर्वानाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावतीशिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इक्षति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसाधारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणो भवो देवश् चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते
श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्मांगैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शंखचक्रगदाकूर्माः शंखो यत्र प्रदृश्यते शंखवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रेतुरलं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिंगलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लंबोष्ठे च दरिद्रं स्यात् पिंगले हानिरेव च लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः ताः सर्वानाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृतपापानां प्रायश्चित्तं य इक्षति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शंखमध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेन्नित्यं चक्रांकितशिलोद्भवं
प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं खंडिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिरनोपचारश्च शालिग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं नारायणो भवो देवश चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकांतं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं संततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्मांगैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शंखचक्रगदाकूर्माः शंखो यत्र प्रदृश्यते शंखवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिंगलं लक्ष्मीनृसिंहदेवानां पृथग्वर्णस्तु दृश्यते लंबोष्ठे च दरिद्रं स्यात् पिंगले हानिरेव च लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुंठे वसते सदा शालिग्रामशिलाबिन्दुर् हत्या कोटिविनाशनः तस्मात् संपूजयेध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः
ताः सर्वानाशमायान्ति विष्णु नैवेद्य भक्षणात् विष्णोः पादोदकं पीत्वा कोटि जन्माघनाशनम् तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिक्षामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजन विस्तीर्णा महाक्षेत्र वसुंधरा शालिग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इक्षति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय सम्भवं शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणो भवो देवश चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं यत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं
वर्तुले च महाश्रियः, चिपिटे च महादुःखम्, शूलाग्रे तुरळं ध्रुवम्, ललाटे शेषभोगस्तु, शिरोपरि सुकाञ्चनम्, चक्रकाञ्चनवर्णानां, वामदेवस्य लक्षणम्, वामपार्श्वे च वैचक्रे, कृष्णवर्णस्तु पिंगलम्, लक्ष्मी नृसिंह देवानां पृथग्वर्णस्तु दृश्यते, लंबोष्ठे च दरिद्रं स्यात् पिंगले हानिरेव च, लग्नचक्रे भवेद्याधिर् विदारे मरणं ध्रुवं, पादोदकं च निर्माल्यं मस्तके धारयेत् सदा, विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं, कल्पकोटिसहस्राणि वैकुंठे वसते सदा, शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः, तस्मात् संपूजये ध्यात्वा पूजितं चापि सर्वदा, शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः, स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः, सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति, दशावतारो देवानां पृथग्वर्णस्तु दृश्यते, ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्, कोट्यो हि ब्रह्महत्याना मगम्यागम्यकोटयः, ताः सर्वानाशमायान्ति विष्णुनैवेद्यभक्षणात्, विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम्, तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। इति श्रीभविष्योत्तरपुराणे श्रीकृष्णयुधिष्ठिरसंवादे शालिग्रामस्तोत्रं सम्पूर्णम्।